श्री विश्वसारोक्त बटुक भैरव पंजर स्तोत्रम। श्री गणेशाय नमः। श्री उमा महेश्वराभ्यां नमः। श्री गुरवे नमः। श्री भैरवाय नमः। देव्यो वाच देवदेव महादेव भक्ताभीष्ट प्रदायक पूर्वं मे सूचितं नाथ ब्रूहि त्वं कृपयाधुना पंजरं बटुकस्यैव सर्वसिद्धिप्रदायकं साधकानां हितार्थाय प्रकाशं कुरु भैरव। भैरव उवाच शृणु देवे प्रवक्ष्यामि बटुकस्य च पंजरं। पंजरस्य देवेशे बृहदारण्यको ऋषे छन्दोनुष्टुप् देवेशे बटुको नाम देवता। ह्रीं बीजं बटुकायेते शक्तिस्तु परिकीर्तिता। प्रणवं कीलकं प्रोक्तमागमज्ञर्विनिश्चितम् सर्वार्थ साधने देवे विनियोगः परिकीर्तितः। अस्य श्री बटुक भैरव पंजरस्य बृहदारण्यकर्षेः अनुष्टुप् छन्दः श्री बटुक भैरव देवता। ह्रीं बीजं बटुकायेति शक्तिः प्रणवः कीलकं सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः। बटुकोऽव्यच्छिरो देशे ललाटे भैरवेश्वरः कपोलौ क्षेत्रपालश्च भूभागे चासिताङ्गकः। खट्वाङ्गधारिणाशायां नेत्रयोर्भूतनायकः ऊर्ध्वस्थैरुरुनाथश्चादरोष्ठे धनेश्वरः चिबुके कुलनाथो व्यान् महेशो मुखमण्डले क्षेत्रेशो कण्ठदेशो व्यात् स्कन्धयोर्वासिने पतिः हृदये कामनाथो व्यात् काम्यग्नो भुजमण्डले पाणौ रक्षेन्महाकालो मार्तण्डो चङ्गुलेषु च उदरे कालकालो व्यात् सर्वज्ञो नाभिमण्डले रक्ताक्षो लिङ्गव्यात्तर्डकोशे सुरेश्वरः कट्यां शूलभृत्पातो वस्तिदेशे अघान्तकः घोरान्तको पातु चोर्धोर्जगने शत्रुतापनः पादयोः पातु कन्दर्पो कल्पान्तो चाङ्गुलेषु च आकेशात् पादपर्यन्तं पातु मां भैरवेश्वरः प्रत्यच्यां पातु भूतेषु यं ये बलिहरोऽवतु प्राच्यां कालविधिः पातु उदेच्यां प्रथमेश्वरः आग्नेय्यां च शिखे पातु नैऋत्यं प्रेतयोऽवतु वायव्यां प्राणदः पातु ऐशान्यामीश्वरोऽवतु इतेदं पंजरं देवे सर्वमन्त्ररहस्यकं पठनात् पाठनात् देवे स्वयं सिद्धेश्वरो भवेत् प्रातः काले पठेद्यस्तु मुच्यते व्याधिबन्धनात् बाणौ मध्ये गते यस्तु पठनात् धनवान् भवेत् सायंकाले प्रपठनात् सर्वसिद्धिमवाप्नुयात् अर्धरात्रे पठेद्यस्तु श्रुतेस्तद्गतमानसः साक्षात् भैरवरूपोऽसौ जायते भुवि मानवः पंजरं भूर्जपत्रेषु चाष्टाङ्गन्धेन लेखयेत् धारयेत् करकण्ठे च बहवो शिरसि यं पुमान् तस्य सर्वार्थ सिद्धिः स्यात् नात्र कार्या विचारणात्
शत्रुदस्यो भयं नैव भूतादिजं भयम् अस्य धारणमात्रेण साधको भुवि जायते अज्ञात्वा पञ्जरं देवे अज्ञात्वा कूटपञ्जरं नाधिकारी भवेत् सोऽपि अजप्त्वा नरकं व्रजेत् तस्मात् पठेत् सदा भक्त्या पातकान्मुच्यते ध्रुवम् इति श्री विश्वसारोक्त बटुका भैरव पंजरम संपूर्णम्।